गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। वैवस्वताख्यमणुपुत्र नभागजात नाभागनामगणरेन्द्रसुतोऽम्बरीक्षः सप्तार्णवावृतमहीदयितोऽभिरेमे त्वत्सङ्गिषु त्वयि समग्नमनः सदैव। त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादपृताः प्रसादं येनास्य याचनमिरुदेऽप्यपि रक्षणार्थं चक्रं भवान् प्रविदधार सहस्रधारम्। सत्त्वादशी व्रतमतो भवदर्शनार्थं वर्षं तदौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं विधन्वन् पूजां द्विजेषु विसृजन् बहुषष्टिकोटिम्। तत्रादपारणदिने भवदर्शनान्ते दुर्वाससास्य मुनिना भवनं प्रभेते भोक्तुं मृदश्च स नृपेण परात्तशीलः मन्दं जगाम यमुनां नियमान् विधास्यन्। राज्ञादपारणमुहूर्तसमाप्तिकेदात् वारैव पारणमकारिभवत्परेण प्राप्तो मुनिस्तदत दिव्यदृशा विजानन् क्षिप्यन् घृतो धृतजठो कृत्यां च धाम सितराम भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्नवदाच्च कम्बे बद्भक्तबाधमपि वीक्ष्य सुदर्शनं ते कृत्यानलं सलभयन् मुनिमन्वधावीत्। धावण्यशेषभुवनेषु भियास पश्यन् विस्वत्रचक्रमभिते गतवान् विरिञ्चं कक्कालचक्रमधिलङ्घ्यदीत्यपास्तः सर्वं ययौ स च भवन्तमवन्तदैव। भूयो भवन्निलयमेत्य मुनिं नमन्तं प्राचे भवान् हमृषे ननु भक्तदासः ज्ञानं तवश्च विनयान्वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन्। तावत् समेत्य मुनिना सगृहीतपातो राजा वश्रुत्य भवतस्त्रमसावनौषीत् चक्रे गदे मुनिरदात् अखिलाशिषोष्मै त्वद्भक्तिमागसि त्रुदेऽपि कृपां च संसन्। राजा प्रदिश्य मुनिमेघसमाम् अणास्वान् सम्भोज्य साधुतं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रथोऽभूत् सायुज्यमाप च समां पवनेशपायाः। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।